కొండల రాయేడే మా కుల దైవము, కొండల రాయేడే మా కుల దైవము. ఎండగాని నీడగాని ఏమైనాగా आगच्छ सुषे కొండల రాయేడే మా स्वसुर महोदय तत् सुप्रभातं स्थगयतु कृपया, दुर्भर शिरोवेदना अस्ति. अस्तु मम पुत्रः न आगतवान् वा? न, इतोपि कार्यमस्ति किल, समयः आवश्यकः स्यात्. प्रायः एकघण्टाभ्यन्तरे आगच्छेत्. एवं वा, समीचीनम्. भवती अतीव श्रान्ता इति दृश्यते. गत्वा किञ्चित् समयं यावत् विश्रान्तिं स्वीकरोतु. तदैव स्वसुर महोदय. గాలి గాని ధూళి గాని కాని ఏమైనా, గాలి గాని ధూళి గాని కాని ఏమైనా. वत्स किमर्थं विलम्बः जातः? पितः मासाभ्यन्तरे लक्ष्यमावश्यं प्राप्तव्यम्, अतएव कार्ये विलम्बः जातः. रम्या आगतवती वा? भवान् अल्पाहारं खादितवान् वा? अस्तु, अहं गत्वा निद्रां करोमि. पितामह, भवते काफी आवश्यकी वा? आवमस्ये. 5 निमेषकालं तिष्ठतु पितामह, इदानीमेव काफी निर्माय आनेष्यामि. छायादिनेति सदैव निःशब्दं पथि प्रदर्शि. श्वः अपि दास्यामि पितामह. अस्तु. रम्ये किम् अभवत्? अतीव शिरोवेदना, किमपि कर्तुं न शक्नोमि. एकं निमेषं यावत् तिष्ठतु. भवच्च कृते काफी निर्मितवान्, पिबतु, शिरोवेदना अपगच्छति. स्वीकरोतु. कथम् अस्ति वत्से? बहु उत्तममस्ति महोदय. पितः भवान् कापी निर्माणं न जानाति खलु, तर्हि कथं निर्मितवान्? किमपि कष्टं नास्ति. एकं विषयं वदामि. वयं यत् इच्छामः तस्मिन् विषये अस्माभिः एव प्रयत्नः करणीयः. अन्यस्य उपरि निर्भराः भवामः चेत् क्रमशः अस्मान् अपि स्वयं विस्मरामः. इदानीं मम चिरकालवाञ्छा पूरिता. प्रातःकाले काफीपानम् इति आकाङ्क्षम् अहं स्वयमेव साधितवान्. भवतां कृते एवं काफीकरणं मम कृते अपि आनन्ददायकविषयः.